शतनाम अष्टोत्तरशतनामस्तोत्रं शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः सौम्याय सुरवन्द्याय सुरलोकविहारिणे सुखासनोपविष्टाय सुन्दराय नमो नमः घनाय घनरूपाय घनाभरणधारिणे घनसारविलेपाय खद्योताय नमो नमः मन्दाय मन्दचेष्टाय महनीयगुणात्मने मर्त्यपावनपादाय महेशाय नमो नमः छायापुत्राय शर्वाय शरतोणीरधारिणे चरस्थिरस्वभावाय चञ्चलाय नमो नमः नीलवर्णाय नित्याय नीलां जननिभाय च नीला भरविभूषाय निश्चलाय नमो नमः वेद्याय विधिरूपाय विरोधाधारभूमये भेदास्पदस्वभावाय वज्रदेहाय ते नमः वैराग्यदाय वीराय वीतरोगभयाय च विपत्परम्परेशाय विश्ववन्द्याय ते नमः गृद्नवाहाय गूढाय कूर्माङ्गाय कुरूपिणे कुत्सिताय गुणाढ्याय गोचराय नमो नमः अविद्यामूलनाशाय विद्याविद्यास्वरूपिणे आयुष्यकारणायापदुद्धात्रे च नमो नमः विष्णुभक्ताय वशिने विविधागमवेदिने विधिस्तुताय वन्द्याय विरूपाक्षाय ते नमः वरिष्ठाय गरिष्ठाय वज्राङ्कुशधराय च वरदाभयहस्ताय वामनाय नमो नमः ज्येष्ठापत्निसमेताय श्रेष्ठाय मितभाषिणे कष्ठौ घनाशकर्याय पुष्ठिदाय नमो नमः स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे भानुपुत्राय भव्याय पावनाय नमोन्नमः धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमः अशेषजनवन्द्याय विशेषफलदायिने वशीकृतजनेशाय पशूनां पतये नमः खेचराय खगेशाय घननीलाम्बराय च काठिन्यमानसायार्यागणस्तुत्याय ते नमः नीलच्छत्राय नित्याय निर्गुणाय गुणात्मने निरामयाय निन्द्याय वन्दनीयाय ते नमः धीराय दिव्यदेहाय दीनार्तिहरणाय च दैन्यनाशकरायार्या जनगण्याय ते नमः क्रूराय क्रूरचेष्टाय कामक्रोधकराय च कलत्रपुत्रशत्रुत्वकारणाय नमो नमः परिपोषितभक्ताय परभीतिहराय च भक्तसङ्गमनोऽभीष्ठफलदाय नमो नमः इथं शनैश्चरायेदं नाम्नामष्टोत्तरशतं प्रत्यहम् प्रजपन्मत्योर्दीर्घमायुर्वाप्नुयात् इति श्रीशनि अष्टोत्तरशतनामस्तोत्रम्